हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। स्कन्दं 6 अध्यायम् 8 नारायणकवचम्। राजा उवाच यया गुप्तसहस्राक्षः सवाहान् नृपसैनिका क्रीडन्निव विनिर्जित्य त्रिलोक्यां बुभुजे श्रियं भगवन् सन्ममाख्याहि वर्मनारायणात्मकं यथा तथायनः शत्रून् येन गुप्तो अल्लयन् हृदे। श्रीशुक उवाच इतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्यते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच दौताङ्घ्रिपाणि राजम्य तव मित्रमुदं मुतः हृतस्वाङ्गकरन्यासो मन्त्राज्ञां प्राकृतश्रुतिः नारायणमयं वर्म सन्नकीर्भय आगते पादयो जाननोरुर्वोः उदरे धृत्यतोरसि मुखे शिरस्यानुपूर्व्यात् ओङ्कारान्दीनि विन्यसे ॐ नमः नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविप्रयात् प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्टपर्वसु यसे हृदयोङ्कारं विकारमनुमोदने चकारं त्रिभुवोर्मध्ये नकारं चितयादिशेत् वेकारं नेत्रयोर्युञ्ஞान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्भुतः सविसर्गं पठन्तं तत् सर्वदिक्षु विनिर्दिशे ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरे ॐ हरिर्विदज्ञां नम सर्वरक्षा न्यस्ताङ्घ्रिपद्मः पदकेन्द्रदृष्टे धरारिचर्मासि गदेषु चाप पाशां दधानो अष्टगुणो अष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः यातो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुकामनोऽभ्यात् त्रिविक्रमः केवतु विश्वरूपः दुर्गेषु अटव्याजिमुखादिषु प्रभुः पायान्नसिंहोऽसुरयोधभारिः विमुञ्चतो यस्य महाटहासं विशो विनेतुर्व्यपदं गर्भाः रक्षद्वसो माध्वरियज्ञकल्पः त्वदं श्रयो नीतधरो वराहः रामो द्विकूटेश्वर विप्रवासेत् सलक्ष्मणो व्यात् भरताग्रजोऽस्मान् मामुग्रदन्वात् कपिला प्रमादात् नारायणः प्रातु नरश्च हासात् दत्तस्वयोगात् योगनाथः पायात् मुनेशा कपिलः कर्मबन्धात् सनत्कुमारो वटुकामदेवा हयशीर्षा मांपति देवहेलनात् देवर्षिवर्यः पुरुषासनान्दरात् कूर्मो हरिर्मान् विरयादशेषात् धन्वन्तरिर्हि भगवान् प्रात्वपत्यात् त्वन्त्वाद्वयाभो वृषभो निर्जितात्मा यज्ञस्य लोकादवदाञ्जनादात् बलोगन क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धष्टुपाखण्डघनात् प्रमादात् कल्किकलेः कालमनात् प्रपातु धर्मावनायो ऋकृतावतारः मां केशवो गतया प्रातरह्यात् गोविन्दा सङ्गममातदेनुः नारायणः प्रातोदात् शक्तिः मध्यन्दिने विष्णुरहीन्द्रपाणिः देवोपराह्ने मधुहो कृतन्वा सायं दतामावतु माधवो मां दोषे हृषीकेशो दातरात्रे निशीतये कोऽवतु पद्मनाभः श्रीवत्सधामा परैरातयेशः प्रत्योषयेशो असितरोजनाथः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः श्रीवत्सधाम चक्रं युधान्दानरदिग्मनेमि भ्रमत्समन्दात् भगवत्प्रयुक्तं दन्तघ्रिधन्दघ्रिध्यरिसैन्यमासु कक्षं यथा पादसखोदाशः गदेशविस्पर्शन विस्फुलिङ्गे निष्पिण्डिजितं प्रियासि कूष्माण्डवैनायक रक्ष रक्षको भूतग्रहान् शूर्णय चूर्णयारी त्वं याददानप्रमतप्रेतमातृपिशाच विप्रग्रह घोरदृष्टि दलेन्द्रविद्रावय कृष्णपूरितो भीमस्वनो हरे हृदयानि कम्पयन्
त्वं दिग्मधारा शिवराणि सैन्यम् ईश प्रयुक्ते मम चिन्ति चिन्ति चक्षूंचि चर्मं च चन्दचादय विषामगोनाघर पापचक्षुषा यन्नो भयं ग्रहेभ्यो भूहेतुभ्यो कृभ्य एव च सरीसृपेभ्यो दंशुभ्यो भूतेभ्यो होभ्य एव वात् सर्वाण्येतानि भगवन् नामरूपाश्च कीर्तनात् प्रयातु संशयं सद्यो येन श्रेण प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्चन्दोमय प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्यो हरे नामरूपयानायुधानि नः बुद्धीन्द्रियमनप्राणा पान्तु पाशुतभूषणाः यथा हि भगवानेव वस्तुतः सच्चयत् सत्येनानेन न सर्वे यान्तु नाशोपद्रवान् यथैकात्म्यानुभावानां विकल्परहित स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैनः सदा सर्वत्र सर्वदा यथैकात्म्यानुभावानां विदिक्षु दिक्षु गमनसमन्तात् अन्तर्बहिः भगवान् नारसिंहः प्रहापयल्लोकपयं सनेन स्वतेजसा गस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजेस्यस्यञ्जसायेन दंशितो असुरयूतपात् एतद्धारयमानस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशे सद्यः साध्व विमुच्यते रघुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजतश्चित् ग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन्नजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेखदा ययौ शीघ्ररथस्त्रीभिः युतो यत्र द्विजशयः गगनान्यपदस्तत्यः सविमानो विवाक्षिराः सवालखिल्यवसनात् अस्ति ज्ञाताय विस्मितः प्रास्य प्राची सरस्वत्या स्नात्वा राम समन्वगात् श्रीशुक उवाच यैदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि उच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तक्रतुः त्रैलोक्यलक्ष्मी भूभुजे विनिर्जित्य मृदे असुरान् श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः।